गणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिक ऋषिः श्रीसीतारामचन्द्रो देवता हनुष्टुप्छन्दः सीताशक्तिः श्रीमत् श्री कीलकं श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः अथ ध्यानम् ध्यायेदाजानुबाहु धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डनं रामचन्द्रम् इति ध्यानम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डोत् रेडि टु कण्टिन्यू